कलाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरञ्जकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभासुनायकं नमामि तं विनायकम् नमामि तं विनायकम् न चेतरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्कृतं नमस्कृतं नमस्करोमि भास्वरम् नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् मचिन्तरूपमन्तहीनमन्तराय कृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिना तमेकदन्तमेव तं विचिन्तयामि सन्ततम् विचिन्तयामि सन्ततम् ॐ विनायकाय नमः। ॐ विघ्नराजाय नमः। ॐ गौरीपुत्राय नमः। ॐ गणेश्वराय नमः। ॐ स्कन्दाग्रजाय नमः। ॐ अव्ययाय नमः। ॐ पूताय नमः। ॐ दक्षाय नमः। ॐ अध्यक्षाय नमः। ॐ द्विजप्रियाय नमः। ॐ अग्निगर्भच्छिदे नमः। ॐ इन्द्रश्रीप्रदाय नमः। ॐ वाणिप्रदाय नमः। ॐ अव्ययाय
नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ सर्वतनयाय नमः ॐ सर्वरीप्रियाय नमः ॐ सर्वात्मकाय नमः ॐ सृष्टिकर्त्रे नमः ॐ देवाय नमः ॐ अनेकार्चिताय नमः ॐ शिवाय नमः ॐ शुद्धाय नमः ॐ बुद्धिप्रियाय नमः ॐ शान्ताय नमः ॐ ब्रह्मचारिणे नमः ॐ गजाननाय नमः ॐ द्वैमात्रेयाय नमः ॐ मुनिस्तुत्याय नमः ॐ भक्तविघ्नविनाशनाय नमः ॐ एकदन्ताय नमः ॐ चतुर्बाहवे नमः ॐ चतुराय नमः ॐ शक्तिसंयुताय नमः ॐ लम्बोदराय नमः ॐ शूर्पकर्णाय नमः ॐ हरये नमः ॐ ब्रह्मविदुत्तमाय नमः ॐ कालाय नमः ॐ ग्रहपतये नमः ॐ कामिने नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ पाशाङ्कुशधराय नमः ॐ चण्डाय नमः ॐ गुणातीताय नमः ॐ निरञ्जनाय नमः ॐ अकल्मषाय नमः ॐ स्वयं सिद्धाय नमः ॐ सिद्धार्चित पदाम्बुजाय नमः ॐ बीजपूरफलासक्ताय नमः ॐ वरदाय नमः ॐ शाश्वताय नमः ॐ कृतिने नमः ॐ द्विजप्रियाय नमः ॐ वीतभयाय नमः ॐ गदिने नमः ॐ चक्रिणे नमः ॐ इक्षुचापधृते नमः ॐ श्रीदाय नमः ॐ अजाय नमः ॐ उत्पलकराय नमः ॐ श्रीपतये नमः ॐ स्तुतिहर्षिताय नमः ॐ कुलाद्रिभेत्रे नमः ॐ जटिलाय नमः ॐ कलिकल्मषनाशनाय नमः ॐ चन्द्रचूडामणये नमः ॐ कान्ताय नमः ॐ पापहारिणे नमः ॐ समाहिताय नमः ॐ आश्रिताय नमः ॐ श्रीकराय नमः ॐ सौम्याय नमः ॐ भक्तवाञ्छितदायकाय नमः ॐ शान्ताय नमः ॐ कैवल्यसुखदानन्दनाय नमः ॐ सच्चिदानन्दविग्रहाय नमः ॐ ज्ञानिने नमः ॐ दयायुताय नमः ॐ दान्ताय नमः ॐ ब्रह्मद्वेषविवर्जिताय नमः ॐ प्रमत्तदैत्यभयदाय नमः ॐ श्रीकण्ठाय नमः ॐ विभुदेश्वराय नमः ॐ रमार्चिताय नमः ॐ निधये नमः ॐ नागराजयज्ञोपवीतवते नमः ॐ स्थूलकण्ठाय नमः ॐ स्वयंकर्त्रे नमः ॐ सामघोषप्रियाय नमः ॐ स्थूलतुण्डाय नमः ॐ अग्रण्यै नमः ॐ धीराय नमः ॐ वागीशाय नमः ॐ सिद्धिदायकाय नमः ॐ दूर्वाबिल्वप्रियाय नमः ॐ अव्यक्तमूर्तये नमः ॐ अद्भुतमूर्तिमते नमः ॐ शैलेन्द्रतन्दोत्सङ्गखेलनोत्सुकमानसाय नमः ॐ स्वलावण्यसुधासार जितमन्मथविग्रहाय नमः ॐ समस्तजगदाधाराय नमः ॐ मायिने नमः ॐ मूषकवाहनाय नमः ॐ हृष्टाय नमः ॐ तुष्टाय नमः ॐ प्रसन्नात्मने नमः ॐ सर्वसिद्धिप्रदायकाय नमः इति श्रीविघ्नेश्वराष्टोत्र शतनामावलिः सम्पूर्णम्। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम्
पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येशानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽज्यायागंश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदैत्पुरुषः पादोऽस्येहाभवात् पुनः ततो विश्वज्जङ्क्रामत् शासनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अच्छरिच्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म युध्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञं तन्वानाः अबध्रन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अजयन्त साध्यारिषयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतं वृषदाज्यं पशुगुंस्थागुंश्चक्रे वायव्यान् आरण्याग्राम्यांश्च ये तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जिज्ञिरे छन्दागुंसि जिज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावोह जिज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं यददुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहू कावूरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पज्झागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीष्णौर्जौ समवर्तत पज्झागुं भूमिर्दिशः श्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचिन्त्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताज्यमुदा जहार शक्रः प्रविद्वान् प्रदिजश्च तस्रः त्वमेवं विद्वान् अमृतैः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वान् अमृतैः भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्म्यं जनयन्तः देवा अग्रे तदब्रुवन् यस्वैनं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मणिषाण अमुं मणिषाण सर्वं मणिषाण ॐ शान्ति शान्ति शान्तिः।
महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये सर्वविघ्नोपशान्तये। अगजानन पद्मार्कं गजानन महर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे एकदन्तमुपास्महे। विनायक नमस्तुभ्यं सततं मोदकप्रियं निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा सर्वकार्येषु सर्वदा। प्रातस्मरामि गणनाथम् अनाथबन्धुं सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्डम् अखण्डलादि सुरनायक बृन्दवन्द्यम् अखण्डलादि सुरनायक बृन्दवन्द्यम्। प्रातर्नमामि चतुराननवन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुंदिलं द्विरसनोत्तमयज्ञसूत्रम् पुत्रं
విలాసచతురం శివయో కుమారం పుత్రం విలాసచతురం శివయో కుమారం. ప్రాతర్భజామ్యభయదం ఖలు భక్తశోకా దావానలం గణవిభుం వరకుంజరాస్యం అజ్ఞానకానన వినాశన హవ్యవాహం ఉత్సాహవర్ధనమహం సుతమీశ్వరస్య ఉత్సాహవర్ధనమహం సుతమీశ్వరస్య. కృష్ణాజినధరం నాగయజ్ఞోపవీతనం బాలేందుశకలం మౌళీం వందేహం గణనాయకం వందేహం గణనాయకం. చిత్రరత్న విచిత్రాంగం చిత్రమాలా విభూషితం కామరూపధరం దేవం వందేహం గణనాయకం వందేహం గణనాయకం. యం బ్రహ్మ వేదాంత విదో వదంతి పరం ప్రధాన పురుషం తధాన్యే విశ్వోద్గతేః కారణమీశ్వరో వా తస్మై నమో విఘ్న వినాయకాయ తస్మై నమో విఘ్న వినాయకాయ. ఏకదంతం మహాకాయం తప్తకాంచన సన్నిభం లంబోదరం విశాలాక్షం వందేహం గణనాయకం వందేహం గణనాయకం. గజవక్త్రం సురశ్రేష్టం
कर्णचामरभूषितम् पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम् वन्देऽहं गणनायकम् मूषकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम् वन्देऽहं गणनायकम् यक्षकिन्नरगन्धर्व सिद्धविद्याधरै सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम् वन्देऽहं गणनायकम् अंबिका हृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मत्तं वन्देऽहं गणनायकम् वन्देऽहं गणनायकम् वन्देऽहं गणनायकम् प्रथमं बालविघ्नेशं द्वितीयं तरुणं भवेत् तृतीयं भक्तविघ्नेशं चतुर्थं वीरविघ्नकम् पंचमं शक्तिविघ्नेशं षष्ठं ध्वजगणाधिपम् सप्तमं पिंगलं देवम् अष्टमोच्चिष्टनायकम् नवमं विघ्नराजं स्यात् दशमं क्षिप्रनायकम् एकादशं तु हेरम्बम् द्वादशं लक्ष्मीं नायकम् त्रयोदशं महाविघ्नं भुवनेशं चतुर्दशं नृत्ताख्यं पंचदशकं षोडशोर्ध्वगणाधिपम् षोडशोर्ध्वगणाधिपम् गणेश षोडशं नाम प्रयतः प्रातरुद्धितः संस्मरेत् सर्वकुशलं सप्रयाति न संशयः।
गजाननं भूतगणाधिसेवितं कपित्थजम्बूफलसारभक्षणम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वर पादपङ्कजम् नमामि विघ्नेश्वर पादपङ्कजम् सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितम् सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं वन्देऽहं गणनायकम् मूषिकवाहनमोदकहस्त चामरकर्णविलम्बितसूत्र वामनरूप महेश्वरपुत्र विघ्नविनायकपादनमस्ते विघ्नविनायकपादनमस्ते विघ्नध्वान्तनिवारणैकतरणिर्विघ्नाटवीहाव्यवान् विघ्नव्याळकुलस्य मतगरुडो विघ्नेभपञ्चाननः विघ्नोतुङ्गगिरिप्रभेदन पविर्विघ्नाब्धिकुम्भोद्भवो विघ्नाघौघ घन प्रचंड पवनो विघ्नेश्वर पातु मां विघ्नेश्वर पातु मां విఘ్నములనడి చీకట్లకు సూర్యుని వంటి వాడవు. విఘ్నములనడి అరణ్యములను దహించు అగ్ని వంటి వాడవు. విఘ్నములనడి సర్పజాతికి గరుత్మంతుని వంటి వాడవు. విఘ్నములనడి ఏనుగునకు సింహము వంటి వాడవు. విఘ్నములనడి పర్వత భేదనమునకు వజ్రాయుధము వంటి వాడవు. విఘ్నము వంటి సముద్రాపోషణమునకు అగస్త్య మహాముని వంటి వాడవు. విఘ్నములనడి పాప మేఘములకు సుడిగాలి వంటి వాడవైన ఓ విఘ్నపతి, నన్ను సర్వదా కాపాడు. వందే నిరంతర సమస్త కళాకలాపం సంపత్కరం భవహరం గిరిజాకుమారం లంబోదరం గజముఖం ప్రణవస్వరూపం లక్ష్మీ గణేశమఖిలాశ్రిత కల్పభుజం లక్ష్మీ గణేశ మఖిలాశ్రిత కల్పభుజం.
ఏకదంతమును దోరపు బొజ్జయు వామహస్తమున్ మెండుగ మ్రోయు గజ్జలును మెల్లని చూపులు మందహాసమున్ కొండొక గుజ్జు రూపమున కోరిన విద్యలకెల్ల నొజ్జవైయుండెడి పార్వతీతనయా ఓయి గణాధిపా ఓయి గణాధిపా ఓయి గణాధిపా నీకు మ్రొక్కెదల్ సుముఖశ్చైకదంతశ్చ కపిలో గజకర్ణకః లంబోదరశ్చ వికటో విఘ్నరాజో గణాధిపః ధూమకేతుర్గణాధ్యక్షः ఫాలచంద్రో గజాననः వక్రతుండశూర్పకర్ణో హేరంబస్కందపూర్వజः షోడశైతాని నామాని యః పఠేత్ శృణుయాదపి విద్యారంభే వివాహే చ ప్రవేశే నిర్గమే తథా సంగ్రామే సర్వకార్యేషు విఘ్నస్తస్య న జాయతే. వక్రతుండ మహాకాయ కోటి సూర్య సమప్రభా నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా. వక్రతుండాయ విద్మహే శూర్పకర్ణాయ ధీమహి తన్నో దంతి ప్రచోదయాత్. ఓం శ్రీ వినాయకో విఘ్నరాజో గౌరీపుత్రో గణేశ్వరః స్కందాగ్రజో విహపూతో దక్షోధ్యక్షో ద్విజప్రియః అగ్నిగర్భచిదింద్ర శ్రీప్రదో వాణీప్రదో వ్యయః సర్వసిద్ధిప్రద సర్వతనయో శర్వరీప్రియః సర్వాత్మక సృష్టికర్తా దేవోనేకార్చితః శివః శుద్ధో బుద్ధిప్రియః శాంతో బ్రహ్మచారీ గజాననః దైమాత్రేయో మునిస్తుత్యో భక్త విఘ్నవినాశనః ఏకదంతశ్చతుర్బాహుశ్చతుశ్శక్తి సంయుతః లంబోదరశూర్పకర్ణో హరిద్బ్రహ్మ విదుత్తమః కాలో గ్రహపతిః కామీ సోమసూర్యాగ్నిలోచనః పాశాంకుశధరశ్చండో గుణాతీతో నిరంజనః అకల్మష స్వయం సిద్ధ సిద్ధార్చిత పదాంబుజః బీజపూరఫలాసక్తో వరదశాశ్వతః కృతీ ద్విజప్రియో వీతభయో గదీ చక్రేక్షు చాపధృత్ శ్రీదోజ ఉత్పలకరః శ్రీపతిః స్తుతిహర్షితః కులాద్రిభేత్తా జటిలః కలికల్మషనాశనః చంద్రచూడామణిః కాంతః పాపహారీ సమాహితః ఆశ్రిత శ్రీకర సౌమ్యో భక్తవాంఛితదాయకః శాంతః కైవల్య సుఖదః సచ్చిదానంద విగ్రహः జ్ఞానీ దయాయుతో దాంతో బ్రహ్మద్వేష వివర్జితః. ప్రమత్తదైత్యభైద శ్రీకణో విబుధేశ్వరః రమార్చితో విధిర్నాగరాజయజ్ఞోపి వీతవాన్ స్థూలకంఠః స్వయం కర్తా సామఘోష ప్రియః పరః స్థూలతుండో గ్రణీర్ధీరో వాగీశసిద్ధిదాయకః దూర్వా బిల్వ ప్రియో వ్యక్తమూర్తిరద్భుతమూర్తిమాన్ శైలేంద్రతందోత్సంగఖేళనోత్సుకమానసః స్వలావణ్యసుధాసారచితమన్మథ విగ్రహः సమస్త జగదాధారో మాయీ మూషకవాహనः హృష్టస్తుష్టः ప్రసన్నాత్మా
सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुज्यतः यः पूजयेद् भक्त्या सिद्धिविनायकं दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् वाप्नोति सर्वविघ्नैः प्रमुच्यते इति श्रीभविष्योत्तरपुराणे विघ्नेश्वराष्टोत्तरशतनाम स्तोत्ररत्नं सम्पूर्णम्।